श्रीदत्तात्रेयवज्रकवचम् श्रीगणेशाय नमः श्रीदत्तात्रेय नमः ऋषिय उवास कथं सङ्कल्पसिद्धिः साद्वेदव्यासकलौयुगे र्मार्थकाममोक्षाणां साधनं किमुदाह्यतम् व्यास उवाच शृणवन्तो ऋषया सर्वे शीघ्रं सङ्कल्पसाधनं सक्रोधोच्चारमात्रेण भोगमोक्षप्रदायकम् गौरी शृङ्गे हिमवतः कल्पवृक्षोपशोभितं दीप्ते दिव्यमहारत्न हेममण्डपमध्यगम् रत्नसिंहासनासीनं प्रसन्नं परमेश्वरं मन्दस्मितमुखाम्भोजम् शङ्करं प्राह पार्वती देववाच देव देव महादेव लोकशङ्कर शङ्कर मन्त्रजालानि सर्वाणि यन्त्रजालानि कृत्सनसः तन्त्रजालान्यनेकानि मया पत्ता श्रुतानि वै इदानीं द्रष्टुमिच्छामि विशेषेण महीतलम् इत्युदिरितमाकर्ण्य पार्वत्या परमेश्वरा करेणामृजसन्तोषात् पार्वतीं प्रत्यभाषत मेदानीं पया सार्ध वृषमारुह्य गम्यते इत्युक्त्वा वृषमारुह्य पार्वत्या सह शङ्करः ययो भूमण्डलं दृष्टं चित्राणि दर्शयन् क्वचित् विन्ध्याचलकान्ते महारण्ये सुदुर्गमे तत्र व्याहं तु मायां तं भिल्लं परशुधारिणं वध्यमानं महावाघ्रं न कथं स्वाम्भिराव्रतम् वज्रकाय समायुतम् अप्रयत्नमनायासं खिन्नं सुखमास्थितम् पलायन्तं मृगं पच्छा व्याघोभीत्या पलायिताः एतदाश्चर्यमालोक्य पार्वती प्राहशङ्करम् पार्वती उवाच किमाश्चर्य मग्रे शम्भो निरीक्षताम् इत्युक्ता स तथा शम्भो दृष्ट्वा प्राह पुराणिवितः शङ्कर उवाच गौरिवक्ष्यामि ते चित्रम् वामनसगोचरम् अदृष्टपूर्वभस्माभिः नास्ति किञ्चिन्न कुत्रचित् मया सम्यक् समासेन वक्ष्यते शृणु पार्वती अयं भिल्ला परमधार्मिका समित्कुशप्रसूनानि कन्दमूलफलादिकं प्रत्यहं वि पीनं गत्वा समादाय प्रयासतः प्रिये पूर्वं मुनीन्द्रेभ्यः प्रयच्छति न वाञ्छति ते अपि तस्मिन्नपि दयां कुर्वते सर्वमो दलादनो महायोगी वसन्नेव निजाश्रमे कदाचिदं स्मरत सिद्धं दत्तात्रेयं दिगम्बरम् दत्तात्रेया स्मरतृग्रामी चेतिहासं परीक्षितुं तत्क्षणात् सोऽपि योगीन्द्रो दत्तात्रेयासमुत्थितः तं दृष्ट्वाश्चर्यतोषाभ्यां दलादनमहामुनिः सम्पूज्याग्रे निषीदन्तं मयोपहुता सम्प्राप्तो दत्तात्रेयमहामुने स्मरत्रोगामी त्वमीते तत् किं वदन्ति परीक्षितुम् मयाध्यसंस्मृतोऽसि त्वं पराधं समाश्वमे दत्तात्रेयो मुनिं प्राह मम प्रकोर्तिरीसृषी अभक्त्या वा सुभक्त्या वा या स्मरेन् मामनन्यधी तदानीं तमुपागत्य ददामि तद्पधि स्फितम् दत्तात्रेयो मुनिं प्राह दलादनमुनीश्वरम् यदिष्टं तद्रुणिष्वं त्वं यत् प्रातोऽहं त्वया स्मृताः दत्तात्रेयं मुनिप्राह मया किमपि नोच्यते क्वचित्ते तन्मे प्रयच्छ मुनिपुङ्गव श्रीदत्तात्रे अवाच ममास्ति वज्रकवचं गृहाणेत्यवदन् मुनिं तथेत्यगीकृतवते दलादनमुनये मुनिः स्ववज्रकवचं प्राह ऋषिच्छन्धापुरासरम् ्यासम फलं तत्र त्र प्रयोजनमशेषतः श्री दत्तात्रेय वज्रकवच मंत्रस्य आपल्या समर्पण मराठी चॅनलचा व्हिडिओ आवडल्यास लाईक सबस्क्राईब व शेअर करायला विसरू नका व नवीन व्हिडिओसाठी बेल आयकॉन प्रेस करा धन्यवाद